சீதாபதே ராம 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 ராம. நம்ம ஏற்கனவே 9வது ஸ்கந்தத்துல 11வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். இப்போ சாரி 17வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். இப்போ 18வது அத்தியாயம் பாராயணம் பண்ணலாம். ராம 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 ராம. राम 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 गोपिका जीवन स्मरण गोविंदा गोविंदा जय जानिकांत स्मरण जय जय राम राम. अद श्रीमद् भागवते नवम स्कंदे 18வது अध्यायम् अद 18th अध्यायः. श्रीशुकोवाच यदिर्ययादि संव्यादिर् आयदिर् वियदिर् कृतिः षडिमे नाहशस्यासन्निन्द्रिय नाहशस्यासिन्द्रियाणीव देहिनः राज्यं नैच्छत् यदि पुत्रः दत्तं तत्परिणामं तत्परिणामवित् यत्र प्रविष्ट पुरुष आत्मानं न भवेत्. अद 18th अध्यायः. श्रीशुकोवाच यदिर्ययादि संव्यादिर् आयदिर् वियदिर् कृतिः षडिमे नाहशस्यासिन् इन्द्रियाणीव देहिनः राज्यं नैच्छति यदि पित्रा दत्तं तत्परिणामवित् यत्र प्रविष्ट पुरुष आत्मानं नावबुध्यते पितृप्रंसते स्थानान् इन्द्राण्या दर्शनात् तुजः प्रापिते अजगरत्वं वै यदिर् अभवन्नृपः सदस्वादिसत् दक्षो भ्रातॄणभ्राता यवीयसः कृतदारो युगजुहोपर्वीं काव्यस्य वृषपर्वणः आदिवाच ब्रह्मर्षि भगवान् काव्यः शत्रुबन्धश्च नावशः राजन्य विप्रयोः कस्मात् विवाहः प्रतिलोमकः. श्रीशुकोवाच एकदा दानवेन्द्रस्य शर्मिष्ठा नाम कन्यका सहि सगर संयुक्त गुरुपत्या भामिनी देवयान्य पुरत्यानि पुष्पितत्रम संकुले प्रचरत् कालिकीदाली नलिनी पुलिनी अबलाः दा जला संयमासत्यः कन्यः कमललोचनाः धीरण्यस्य सुदुगुलानि भुजह्रुः सिञ्चितोर्मितः वेक्षरजन्तं गिरिशं सह देव्या वृषस्थितं सकतोत्साहसोत्तेर्य वासंसि पर्युदुर्वेडिता स्त्रियः शर्मिष्ठा अजानति वासो गुरुपुत्रः समव्ययत् स्वीयमत्वा प्रकुपितः देवयानीदम् अब्रवीत् अहो निरीक्षता अहमस्य दास्यः कर्म स्यासाम्प्रदम् अस्मदाद्यं कृतवधिः सुनीवः हविरात्परे यैरिदं तपसा सृष्टं मुखं पुंसः परस्य दार्यते यैरिह चोदिः शिवः पन्थश्च दर्शितः यान् वृन्दः वन्तन्ति उपदिष्टन्ते लोहनादः सुरेश्वरः भगवान् अभी विश्वात्मा पावनः श्रीनिकेतनः वयं तत्रापि प्रगभः शिष्यास्य न पितासुरः अस्मदाद्यं तदवधिः श्रोत्रभेदं विवासति एवं समन्ति शर्मिष्ठः गुरुपुत्रीम् अभाषत येषा स्वसन्त्युरङ्गीव दर्शदच्छता आत्मवृत्तम् अविज्ञाय कथ्यसे बहु भिक्षुकी किं न प्रतीक्षसे अस्माकं गृहान् बलिभुजो यत एवं विधिः सुपरुषैः श्रुत्वा आचार्य सुधां सदीं शर्मिष्ठा प्राक्षिपत् कूपेः वास आदाय मञ्जना तस्यां गदाय स्वगृहं ययादिर्मृगयां चरन् प्राप्तो यथृच्छया कूपे जलातिहितां तदर्शः तत्त्वा स्वमुत्तरं वासस्तस्मै राजा विवाससे गृहीत्वा पाणिनाग्बाणिम् उज्जहार तया परः तं वीरमाहौसनसि प्रेमनिर्भरया गिरां राजा स्वया गृहे धर्मे पाणिः फलफलं जयः हस्तग्राहो अपद अपरो मा बुद्ध गृहीतायास्त्वया हिमे येष कृतो वीरः सम्बन्तो नौ न पौरुषः यदिदं कोपलग्नाय भवनो दर्शनमः न ब्राह्मणः मे भवितः हस्तग्राहो महापुज कचस्य बार्हस्पत्यस्य सापत् यमशवं पुरा ययादिर् अणुविप्रेतं दैवोपहृतमात्मनः मनस्तु तत्कथं बुद्ध्वा तदिचक्राह तत्त्वचः गते राजने सा वीर्हे तत्रस्मिन् रुदति पितुः
न्यवेदयत् तदा सर्वमुक्तम शर्मिष्ठया कृतम दुर्मणा भगवान् कार्यः पौरोहित्यं विगर्ह्यन् स्तुवन् वृत्त्यं च कापोदिं दहित्रास ययो पुरात् वृषवर्वा तमाज्ञाः प्रत्यानीक विवक्षितम् गुरं प्रसादयन् मत्तः पादयोः पतितपतिः क्षणात्ताम् अन्युर्भगवान् शिष्यं व्याचष्ट भार्गवः कामस्यः विगक्रियतां राजन्नयनां त्यक्तुमिहोत्सहे तदित्यवस्थिते ब्राह देवयानि मनोगतम् पित्रा दत्त यदो यास्ये श्रावणगायाद् समामनुः श्रावणं तत् सङ्कटं वीक्ष्य तदर्थस्य च कौरवं देवयानं पर्यचरत् स्त्रीसहस्रेण दासवत् आकृशाय सुतां तत्त्वा सह शर्मिष्ठयोषण तमः राजन् शर्मिष्ठां मादास्तल्पे न गर्हिचित् विलक्ष्यौसनसिम राजन् शर्मिष्ठाः स प्रजां क्वचित् तमेव बबरे रहसि सख्यः पतिमृदौ सदि राजपुत्रास्थितो अपत्ये धर्मं चावेक्ष्य धर्मवित् स्मरन् शुक्रवचः काले दिष्टमेवाप्यपत्यत यदं च दुर्वसं चैव देवयानि व्यजायत दृह्यं चाणं च पूर्वं च शर्मिष्ठा भाष्यपर्वणि गर्भसम्भवम् आसुर्या भर्तृविज्ञाय मां वाणिनि देवयाने पितृगेहें ययो क्रोध विमूर्छिता प्रियामणुगतः कामिः वचोभिरुपपन्त्रयन् न प्रसादगिदं सौख्य पादसम्भाषणादिभिः सुखस्तमाह कुपितः श्रीकामः अनृतपुरुषः त्वां जरा विशदां बन्तः विरूपकरणी नृणाम यद्रुवाच अतृप्त अस्म्यत्य कामानाम् अब्रह्मण्य दुहितरि स्मदे व्यत्यस्यदां यदा कामं वयसः यो अधिदास्यते इति लप्तव्यवस्थानः पुत्रं ज्येष्ठम् अवोचत यदोतात् प्रतिच्छेमं झरां देहि निजं वयः मातामहः कृतां वत्स न धृत्तो विषयेष्वहं वयसा भवदीयेन रंसे कतिपया समाः यदुर्वाच नोत्सहेजरः स्थादुमन्तरः प्राप्तया भव आविदित्वः सुगं ग्राम्यं वैदृश्यं नयति पुरुषः दुर्वसश्चोदितः पित्रा दुह्यश्चानुश्च भारत प्रत्यासक्युर अधर्मज्ञः क्षणित्ये नित्यपत्ययः आपृच्छद्धनयं पूर्वं वयसोणं गुणाधिकं नत्वम् अक्रजवत् वत्स मां प्रत्याख्यातुमर्हसि पूर्वरुवाच कोणलोके मनुष्यन्त्र पितृ आत्मकृत पुमान् प्रतिकर्तुं समो यस्य प्रासादात् विन्तते परम उत्तमश्चिन्तितं कुर्यात् प्रोक्तकार्ये तु मध्यमः अधमः अश्रद्धया कुर्यात् आगत्वच्छरितं पितुः इति प्रबोधितः पूर्वो प्रत्यकृष्णजरां पितुः स्वापि तत्पयसा कामान् यदा जुजुषे तद्नृपः सत्त्वत्वीपपदिः सम्यक् पितृवत् पालयन् प्रजः यदोपजोषं विषयात् जुजुषे अव्याहतेन्द्रियः देवयान्याप्यनुदिनं मनोवाक्देहवस्तुभिः प्रयस परमां प्रीतिमुवाह प्रेयसे सहरः अयजत् यज्ञपुरुषं हृदिभिर्भूरिदक्षिणैः सर्वदेवमयं देवं सर्वदिवेदमयं हरिं सर्वदेवमयं देवं सर्ववेदमयं हरिं यस्मिन्निदं विरचितं व्योम्नीव जलदावलिः नानेव बाधिनाबाधिः स्वप्नमाया मनोरथः तमेव हृदि विन्यस्य वासुदेवं गुहाशयं नारायणम् अणीयांसं निराशिरयजत् प्रभुम् एवं वर्षसहस्राणि मनसृष्टिर्मनसुगं विदधानो अवे नातृप्यत् सार्वभौमः कडीन्द्रियैः श्री हरि नमः शरणः श्रीमद्भागवते महापुराणे पारमहंस संहितायां नवमस्कन्धे अष्टादशाध्यायः श्री हरि नमः शरणः गोपिकाचरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम अध्यायः श्रीशुकोवाच स इत्थमाचरण कामान् त्रयणो अपक्ष्णमम् आत्मनः भूत्वा प्रियाय निर्भिन्नः गादां यदाम् अहायद शृणु वाल्कव्यमं दादां मत्पिता च यदां भुवि धीरा यस्यानुशोचन्ते वनेक्राम निवासिनः वस्तयेको वनेक्रो कश्चित् विशिन्वन् प्रियमात्मनः तदर्शकोऽपि पतितं स्वकर्म वसगामचां तस्य उत्तरणोपायं वस्तः कामे विचिन्तयन् यदत्ततीर्कमुत्तृप्तः विषाणाक्रेण रोदसे स्वोत्तीर्य कोपातो शुश्रूणिः तमेव चकमे किल तया वृत्तं समुत्वीक्ष्य बह्व्याजाः कान्तकामिनीः हीबाणं स्मश्रुलं प्रेष्टं मीर्वांसं जाबुगोविदं स योगो अजवृषस्तासां बह्वीनां प्रतिवर्तनः प्रेम कामग्रहग्रस्तः आत्मानं नावपुत्यत तमेव पृष्ठतमया तममाणम् अचाञ्जया
विलक्ष्य कोपसंविघ्नः नामृष्यत् वस्तुकर्म तत् तं दुष्कृतं सुहृद्रूपं कामिनं क्षणसौहृदं चिन्तया राम उत्सृज्य स्वामिनं दुःखिता ययो स्वविचारणगतहस्त्रैणः कृपणस्तां प्रसादितं कुर्वन् यडविडाकारम् आशक्नोति पदि संस्थितं दास्यस्तत्र त्यज कश्चित् अचास्वाम्य छिनत् रुषा लम्बन्तं वृषणं भूयः सन्तते अत्ताय योगवित् संवत् वृषण स्वाभिः ख्यतया कोपलप्तया कालं बहुदितं वत् हे कामे नात्यावे दृश्यते तथाहं कृपणः सुप्रभवत्या प्रेमयन्त्रितः आत्मनो नाभिजानामि मोहितस्तव माययः यत् पृथिव्यां व्रीहि एवं हिरण्यं पशवस्त्रियः न दुह्यन्ते मनप्रीतिं वंशकामहतस्य देहे न जातुकाम कामानाम् उपभोगेन संव्यधिः हविषा कृष्णवत्मेः भूयः एवापि वर्तते यदा न कुरुते भावं सर्वभूते स्वमङ्गलं समदृष्टेस्तदा पुंसः सर्वसुगमया दिशः यादश्च च दुर्मदिभिर्जीर्येदो यान जीर्यते तां तृणां दुःखनिवहाम सर्वकामो द्रुतं त्यजेत् मात्रा स्पर्शा दुहित्रः नावे विक्तासनो भवेत् बलवान् इन्द्रियक्रामः विद्वांसमभिकर्षति पूर्णं वर्ष सदस्यमेः विषयान् सेवदो असकृत् तथापि चाणसवनं तृष्णां तेषु उपजायते तस्मादेतामहं त्यक्तः ब्रह्मण्यादाय मानसं नित्यं निरहङ्कारश्च चलिष्यामि मृगैः सह दृष्टं सुतमसत् भूत्वा नानुत्यायन्न संपिसेत् संसदं चात्मनाशं च तत्र विद्वांस आत्मदृक् इत्युक्त्वा नाकुशो जायां तदिगं पूर्वे वयः दत्त्वा स्वं जलसं तस्मादादते भगदस्पृह दिशि दक्षिणपूर्वस्यां दक्षिणपूर्वस्यां दृश्यं दक्षिणतो यदुं प्रदिश्यां दुर्वसं चक्र उदीच्याम् अणुमीश्वरं भूमण्डलस्य सर्वस्य पूर्वमहत्तमं येषाम् अभिषिच्याकृजां तस्य वशे स्थाप्य वनं व्ययम् आसे विदम वर्षभूषण षड्वर्गम विषयेषु न सह षणेन बुमुचे नीडम जातपक्ष इव त्यजः स तत्र निर्मुक्त समस्त संग आत्मानुभूत्यं विदुत त्रिलिङ्गः पर्यामले ब्रह्मणि वासुदेवे लेवे गतिम बाघवतिं प्रदितः सत्त्वा गादां देवयानी मेन प्रस्तोपमात्मनः श्रीवंशः स्नेहवैक्लव्यात् परिहासं इवेदितं सा सन्निवासं सुहृतम प्रभायां विव गच्छतां तंत्राणम माया विरचितं प्रभोः सर्वत्र संगमोत्सुज्यः स्वप्नोपमन्येन भार्गवी कृष्णे मन समावेश्य यदुनुल्लिङ्गमात्मनः नमस्तुभ्यं भगवते यदुनुल्लिङ्गमात्मनः नमस्तुभ्यं भगवते वासुदेवाय वेदसे सर्वभूतादिवासाय शान्ताय बृहते नमः श्री हरे नमः शरण नमः गोविगाय स्मरण गोविंद गोविंद गोविगाय स्मरण गोविंद गोविंद आदिविंशत्यः श्रीशुकोवाच पूर्ववंशं प्रवक्ष्यामि यत्र जातासीत् भारत यत्र राजर्षि वंशः ब्रह्मवंशाश्च जगतिः जनमेजय ह्यवद्भूरः प्राचीनवंश तत् सुतस्ततः रविर अधः नमस्यर्वैः तस्मात् चारुपदो अभवत् तस्य तस्माच्चारुपदो अभवत् तस्य श्रुत्युर् पुत्रस्तस्मात् बहुगवस्ततः संयादिस्तस्य अहं यादि रौत्रास्वस्तत्सुद स्मृतः हृदयस्तस्य वृक्षयोः स्तण्डिलेयोः कृतेयुगः जलयोः सन्दिदेयुश्च धर्मसत्यहृदयेयपः दशते अप्सरसः पुत्रः वनेयुश्चावमः स्मृतः कृतार्चाम् इन्द्रियाण्येव मुख्यस्य जगदात्मनः हृदययोः रन्दिवारो अभूत् त्रयस्तस्य आत्मजा नृपं सुमतिद्रव अप्रतिरथः अन्व अप्रतिरथात्मजः तस्य मेधादितिस्तस्मात् प्रस्कान्वात्या तुजातयः पुत्र अभूत् सुमते रैप्यो
दुष्यन्तस्तत्सुतो मदः दुष्यन्तमृगयां जातः खण्डवाश्रमपदं खण्डवाश्रम कन्वा मुत्रावृत्त समुदयरैभ्यः दुष्यन्तस्तत्सुतो मदः तस्य मेधादिति तस्मात् प्रस्कान्वाद्य यजादयः मुत्रावृत्त समुदयरैभ्यो दुष्यन्तस्तत्सुतो मदः दुष्यन्तमृगयां जातः खण्डवाश्रमपदं गतः तत्रासीनं स्वप्रभया मण्डयन्तीं रमामिव विलोक्य सत्यो मुमुखे देवमायामिव स्त्रियं बभाषितां परारोहां बडहि कतिपयैर्वृतः तत्दर्शन प्रमुदितः सन्निवृत्त परिश्रमः पप्रच्छ कामसन्तप्तः प्रहसन् लक्ष्मया गिरा हात्वं कमलपत्राक्षि कस्यासि हृदयङ्गमे किं वा चिकीर्षितं तत्र भवत्या निर्जने वने त्यक्तं राजन्यतनयां यद्यहं त्वां सुमत्यमे न हि चेदः पौरवाणाम् अधर्मे रमते क्वचित् शकुन्तलोवाच विश्वामित्रात्मजैवाहं त्यक्तः मेनकया वने विश्वामित्रात्मजैवाहं त्यक्तः मेनकया वने वेदे दत्त भगवान् कन्वो वीर किं कर्मामदे आस्यतं ह्यरविन्दाक्ष गृह्यतामर्हणं जनः भोज्यतां सन्ति निवारा पुच्छतां यदि रोचते दुष्यन्तोवाच उपपन्नमिदं सुप्रदात् जातः कुशिकान्वये स्वयं हि वृणेदे राक्तं कन्यका सदृशं वरम् ओमित्युक्ते यथा धर्मम् उपयेमे शकुन्तलां गान्धर्वविधिना राजा देशकालविधानवित् अमोघवीर्य राजऋषिर्महिष्यां वीर्यमाददेः स्वबोधे स्वपुरं जातः कालेन असूदसासुदं खण्वकुमारस्य वने चक्रे समुचितः क्रियाः बद्ध्वा मृगेन्द्रास्तारसा क्रीडति स्म स बालकः तां दुरत्यय विक्रान्तम् आदायः प्रमोदोत्तम हरिरांसं स सम्बोधं बत्र अन्तिकम् आगमत् यदा न जगृहे राजः भार्यापुत्रा वाणिन्दितो शृण्वतां सर्वबोधानोख्यः वागाः शरीरिणी मातावस्त्र पितुपुत्र येन जातः स एव सः परस् मातावस्त्र पितुः पुत्र येन जातः स एव सः परस्वपुत्रं दुष्यन्तमापमंस्ताः शकुन्तलां रेदोदः पुत्रो नैर्हि नरदेव यमक्षयात् त्वं चास्य दादा गर्भस्य सत्यमाह शकुन्तला पितर्युवरदे स्वाभिः चक्रवर्ती महाशः महिमा गीयते तस्य हरिरंस भुवो गुपि चक्रं दक्षिणहस्ते अस्य पद्मकोशास्य पादयोः ईजे महाभिषेकेनः स्वाभिषिक्तो आदिराट् विभुः पञ्च सदा मैत्रिर्गङ्गायामनु वाजभिः मामदेयं पुरोधाय यमुनायामनु प्रभुः अष्टसप्तति मेत्यास्मान् भवन्त प्रददत् यवसु वार्धस्य हि तौषन्देर् साचिगुणे चितः सहर्षं तद्वत्पशो यस्मिन् ब्राह्मणागा विपेचिरे त्रयस्त्रिंशच्छतं ह्यस्मान् बत्वा विस्मापयन् नृपान् तौषन्दिर् अत्यगान् मायां देवानां गुरुमायुजौ गृहं शुक्लददः कृष्णान् हिरण्येन परिवृतान् अदत् कर्मणि मश्नारे वेदाने चतुर्दश वरदस्य महत्कर्म न पूर्वे नाबरे नृपाः नैवाभुर्नैव प्राप्स्यन्ति बाहुप्यं त्रिदीपं यथा किरातकोणान् यवनान् अन्त्रान् कङ्गान् कशाञ्चकान् अब्रह्मण्य नृपश्चाहन् म्लेच्छान् दिग्विजये अखिलान् चित्वा पराशरा देवान् ये रसोकांसि बेजिरे देवस्त्रियो रसामृतः प्राणिभिः पुनराहरत् सर्वकामान् दुदुखदुः प्रजानं तस्य रोदसी समस्त्री नव साहस्रीर्दिक्षु चक्रमवर्तयत् स सम्राट् लोकपालाख्यम् ऐश्वर्यं मदिराट् श्रियं चक्रं चास्कलितं प्राणान् ऋषित्युपररामः तस्य सन्नद्धवद्वैदत्य पत्न्यस्तिष्ठः सुसम्मताः जक्षस्त्याहपयात् पुत्रान् आनुरूपा इतिरिते तस्यैवं विदते वंशे तदत्तं यजतः सुतमं वरस्तोमेन वरदहो भरद्वाज उपाततुः अन्तर्वत्यं प्रातृपत्न्यां मैथुनाः बृहस्पतिः प्रवृत्तभारितः गर्भं सप्त्वा वीर्यमवासृजत् तं त्यक्तकामम् अवदः वर्तुत्याह विशङ्कितां नाम निर्वचनं तस्यः श्लोकमेनं सुराजगुः मूढे बले त्वाजमिमं वरद्वाजं बृहस्पतिः यादो यदुक्त्वा पितरः वरद्वाजः सतस्त्वयं चोत्यमाणं सुरेर्येवं मत्वा विदतमात्मजं
कैसजन्य मर्द अभिप्रन्ने दत्त अयम विदते अन्वये। श्री हरे नमः शरण शरण नमः गोविंद गोविंद गोविंद। जय सुन जय राम राम। अदयोगो विंशत्ययः श्रीशुकोवाच श्रीशुकोवाच वेदस्य सुतो बन्धिर् बृहत्शत्रुदयस्ततः महावीर्यो नहुरो गर्गः सकृतिस्तु हरात्मजः गुरुश्चः रन्तिदेवश्च संकृतेः पाण्डुरन्तरः रन्तिदेवस्य हि यदयश इहामुत्र च हि यदि वेद वेद वेत्तस्य तदः लप्तं बुभुक्षतः निष्किञ्चनस्य धीरस्य सकुटुम्बस्य सीदतः यदि अष्टचत्वारिंशत् अहन्य अभिवदस्कलं तदपायस संयामम द्वयम प्रादुरुपस्थितम तत्स प्राप्त कुटुम्बस्य श्रुतभ्याम जातवे पतोः अदिति ब्राह्मणः काले भक्तकामस्य चागमन्ते तस्मै संख्यपजत् स अन्नमातृत्य शत्रयान्वितः हरिं सर्वत्र संवत्सन स भुक्त्वा प्रयुगो त्यजः अदान्यः भक्षमाणस्य विभक्तस्य महीपदे विभक्तं व्यभजत् तस्मै वृषलाय हरिं स्मरन् काले सत्रे तमन्यो अगात् अदितिः स्वभिरावृतः राजन्मेः दैदामन्नम सगणाय बुभुक्षते स आतृत्य अवशिष्टम यत् बहुमान पुरस्कृतम तस्य तत्त्वा नमश्चक्रे स्वप्यः स्वपदये विभुः पानीयमात्रम् उच्चेशं तच्चैः परितर्पणं पार्षदः पुरुगसो अप्याहदभो देह्य अशुभस्य मे तस्य तं करुणं वाचं निसंजय विपुलश्रमां कृपया पुरुष संदप्त इदमहमृतं वचः न कामय अहम गतिम ईश्वरात् पराम अष्टत्युक्तम अवनर्वपं वा आत्यं प्रपत्य अखिल देहपाचाम अंतस्थितो येन भवन्त्य दुःखाः शत्रुश्रमं तात फलिश्रमश्च दैन्यं क्रमः शोक विषाद मोहः सर्वे निवृत्तः कृपणस्य जन्तु जिजी विशो जीव जलार्पणान् मे यदि प्रभाष्य पाणियं म्रियमाणः पिपासया पुल्कसायाद दात्तीरो निसर्ग करुणो नृपः दस्य त्रिभुवनाधीशाः फलादः फलमिच्छताम आत्मनं दर्शयान् चक्रुर्माया विष्णु विनिर्मिताः सवे देव्यः नमस्कृत्य निस्सङ्गः भगवतस्पृहः वासुदेवे भगवती भक्त्यः चक्रे मनस्परम् ईश्वरालम्बनं चित्तं कुर्वतः अनन्यरातसः माया गुणमयी राजन् स्वप्नवत् प्रत्यलीयते तत्प्रसङ्गानुभावनः रन्दिते वाणुपत्तिनः अभवन् योगिनः सर्वे नारायण परायणः गर्गाचिनिस्ततो गर्गः शत्रत् ब्रह्म ह्यवर्तते दुरदक्षयो महावीर्यात् तस्य त्रय्यारुणे कविभिः पुष्करारुणिरित्यत्र य ब्राह्मणगतिं पदाः बृहक्षत्रस्य पुत्रः अभूत् अस्ति यत् हस्तिनापुरम् अजमेढ पुरीमेढश्च हस्तिनः अजमेढस्य वंश्यः स्युः प्रियमेधादयो प्रजाः अजमेढात् बृहदिषु तस्य पुत्रो बृहत्तनुः बृहत्कायस्ततस्तस्य पुत्रः आसीत् जयत्रतः तत्सदस्तस्य क्षणजत् समजायत वज्रास्व दृढहनो काश्यः वत्सस्य तत्सदः रुचिरास्पदसुत पारः प्रदेशेनस्तदात्मजः पारस्य तनयः देवस्तस्य पृष्ठशतं तबुत् पुत्रशतं तबुत् स कृत्यं सुखकन्यायां ब्रह्मदत्तमजिजनत् स योगी गविभार्यायाम विश्वक्सेन मदात् सुतं जैगीषभ्यो उपदेशेन योगतन्त्रं चकारः उदक्स्वनस्तस्मात् बल्लादो बार्कदीशवाः यवीनरः त्रिमिडस्य कृतिमांस्तत्सुतः स्मृतः नाम्ना सत्यतदेस्यस्य दृढनेमिः सुभाष्पत् सुमतिस्तस्य पुत्र सन्नदिमांस्ततः हिरण्यनाभत् यो योगं प्राप्य जगत्स्पृशत् सहितः प्राच्य साम्नां वै नीव शुक्रायुधस्ततः राक्षसैन्य सुवीरो अधः
शिबिरस्य रिपुञ्चयः तदहो बहुरथो नामः पुरिमेड अप्रजो अभवत् नलिन्यम् अजमीरस्य नीलः शान्ते सुतस्ततः शान्ते सुशान्तिस्तत्पुत्रः पुरुषः अर्कस्ततः अभवत् बर्म्यास्पस्तनयस्तस्य पञ्चसन्मुद्गलादयः यवेनरः बृहदिषु काम्बिल्य संजय सदः पार्यास्पः प्राह पुत्रमेः पञ्चासनं रक्षणाय हि विषयाणम् आलमिमे इति हि पञ्चालसं क्षितः मुद्गलात् ब्रह्मनिर्वृत्तं गोत्र मौकुल्य संक्षितं वेदनं मुद्गलात् वार्म्यात् दिवोदास पुमानभूत् अहल्या कन्यका यस्यां सान्दानन्दस्तु सदानन्दस्तु अहल्या कन्यका यस्यां सदानन्दस्तु कोदमात् तस्य भृत्यतुतिः पुत्रः तनुर्वेद विशारदः शरत्वंशात्सुतो यस्मात् उर्वशी दर्शनात् किल सरस्तंभ अपदत्त रेदो मिथुनम तत् अपच्युपम तत्र स्वः कृपया कृष्णात् चन्दनुर्मृगयां चरन् कृप कुमार कन्या छः द्रोणपत्नी अपवत् कृपी शरीर में शरीर में गोपिका शरीर में गोपिका जीवन गोविंद गोविंद जय जानिकांत स्वामी जय जय राम राम अदत्वाविंशत्यः शिशुवाच मित्रेयश्च दिवो दासः श्रवणस्तत्सुतो नृपः सुदासः सहदेव आद स्वामघः जन्तुजन्मकृते तस्य पुत्र शतं देशं यविज्ञानपुरुषतत्सुतः द्रुपदो तस्यः दृष्टत्युम्नादय सुताः दृष्टत्युम्नात् दृष्टकेतुर्वाल्म्यां पञ्चालका इमे यो अजमेढसुतः स्कन्धः वृक्षः संवरणश्रुतः अपत्यंसो जघन्यायमा कुरुक्षेत्रपतिः कुरुः परीक्षित सदनुजह्नुर् विशदास्ते कुरोसदाः सुखत्रो अवत् सुदनुषश्चवणो अद तदकृतिः वसस्तस्योपरिचरो बृहत्तदमुखास्ततः कुशाम्बमत्स्य प्रत्यक्र चेदिपात्याश्च चेदिपः बृहत्तत् कुशाक्रो अवत् ऋषभस्तस्य तत्सतः जगतः सत्यहितो अपत्यं पुष्पवांस्तत्सदो जहुः अन्यस्यां चापि भार्यायां सकले ते बृहत्तदात् ते मात्रा बहिरुत्सृष्टे जर्या चापि सन्ति ते जीवेद क्रीडन्त्यः जरासन्त अभवत् सुतः ततश्च सकतेव अभवत् सोमाभिर्यच्छुतश्रवः परीक्षित अणुपत्य अभूत् सुरदः नाम जाह्नवः अदो विदरतस्तस्मात् सार्वभौमस्तदो अभवत् जयसनस्तत्तनयो राधिगो अदो अयुधो ह्यभूत् अदश्च क्रोधनस्तस्मात् देव अदिति अमुष्य च ऋष्यस्तस्य दिलीप अभूत् प्रदीपस्तस्य चात्पचः देवाभिः सन्तनस्तस्य बाह्लिक इति चात्पचः यद्राज्यं परित्यजः देवाभिस्तपनं गतः अभवत् शन्तनो राजा प्राङ् महाभीष संज्ञितः यं कराप्यं स्पृशति जीर्णं यवनमेधि सः शान्तिमाप्नोति शैव क्रियां कर्मणाद्येन सन्तनुः मम समात्मादर्श सत्राज्ये न भवर्ष यदा बुभुः शान्तनुर्ब्राह्मणैरुक्तः परिवेत्तायम् अक्रबुक् राज्यं देह्य अक्रजायासु परराष्ट्रे विवृत्तये एवमुक्तो त्यजेज्येष्ठं चिन्तयामास स्वब्रवीत् तन्मन्त्रे प्रहितैर्विप्रैर्वेदात् विप्रंसितो गिरा वेदबाधादिवादान् वै तदा देवो वपश्यः देवविर्योगमास्ताय हलभक्राममाश्रितः सोमवंशे खलु नष्टः कृतादः स्थापयिष्यति पाखलिगात् सोमदत्तो अभूत् भूरि शवास्ततः सलश्च शान्तनरासीत् लङ्कायां भीष्मो आत्मवान् सर्वधर्मविदां सृष्ट महाबाहवद कविः वीरयूदाक्रणीर्यः राम अपि विधिरुदोषितः शान्तनो दाशकन्यायां चित्रे दाशकन्यायां जग्ने चित्राङ्गदो सुतः विचित्रवीर्यश्चावर्जो नाम्ना चित्राङ्गदो हतः यस्यां पराशरत् साक्षात् अवतीर्ण हरे कलह वेदगुप्तो मुनिकृष्णः यदः अहमिदं मत्यकाम यत्त्वा स्वशिष्यान् महिलादीन्
भगवान् बादरायणः भक्ष्यपुत्राय शान्तः परं गुह्यमिदं जहौ विचित्रवीर्यो अदो बाह काशीराज सुधे बलत् स्वयं बलत् उपानीते अंबिकां बालिके उभे तयोर आसक्त हृदयो गृहीतो यक्ष्मणा गृहमृतः क्षेत्र प्रजस्य वै भ्रातुर् मातृक्तः बादरायणः धृतराष्ट्रं च पाण्डुं च विद्रम चाप्याजे जनत् धृतराष्ट्रं च पाण्डुं च विद्रम चाप्याजे जनत् गान्धार्यं धृतराष्ट्रस्य जज्ञपुत्र सदं द्रवः तत्र दुर्योधनः ज्येष्ठः दुच्छला चाभिकन्यकः सावन्मैदनदत्तस्य पाण्डव कुन्त्यां महारथः जादा धर्मानिलेन्द्रेभ्यो युधिष्ठिरं मुखाश्रयः नकुलसहदेवस्य नासत्यदर्शयोः द्रौपद्य पंचभ्यः पुत्रास्ते पितरो अभवन् युधिष्ठिरात् प्रतिविन्त्यः सुदसेनो मृगोदरात् अर्जुनः सुदकीर्तिस्तु सदानिकस्तु नाकुली सहदेव सुदः राजन् सुदकर्मा हतापरे युधिष्ठिरत् तु पौरव्यां देवगः अद गडोत्कचः भीमसेनाथिडिम्बायां काल्यां सर्वगतस्ततः सहदेवत् सुशत्रुन्थो विजयासूद पार्वती करुणमत्यं नकुलः निरमित्रं तदार्जुनः इरावन्तम् उलूप्यन्वै सुदायमं बभ्रुवाहनं मणिपुरपदे स्व अभिहितपुत्रः पुत्रिका सुतः तव कुलादः सुपुत्रायाम् अभिमन्युर् अजायत सर्वादिरथचित् वीर उत्तरायां ततो भवान् परीक्षिणेश कुरुषः द्रोणिर् ब्रह्मास्त्रतेजसा तं च कृष्णानुभावेनः सजीवः मोचितो अन्धकात् तवे मे तनयास्ताद जनमे जय पूर्वकाः सुदुसेन भीमसेन उग्रसेनश्च विद्यवान् जनमेजयस्त्वां विदित्वः तक्षकान् निधनं पदम् सर्वान् वै सर्वयाहाप्नौ स पश्यति प्रशान्वितः आवश्यकं पुरोदः दुर्गम्यदयात् समन्तात् पृथिवीं सर्वां चेत्ता यक्षति चात्परिः तस्य पुत्रः सदा निघो याज्ञवल्क्यात् त्रयीं फटन् अस्त्रज्ञानं क्रियाज्ञानं सौनघात् परमेष्यति सहस्राणिकस्तत्पुत्रस्तदश्चैव अश्वमेधजः आसीम कृष्णस्य दास्य आसीम कृष्णस्तस्याभिः नेमि चक्रस्तु तत्सुतः कदापगे हृदयनत्या कौशाम्ब्यां साधुवत्स्यति वक्तस्तदच्छत्रदस्य तस्मात् अविरदक् सुतः तस्मात् वृष्टिमांस्तस्य सुषेणो अद महीपतिः सुनीतस्तस्य प्रविदः दुःसक्षुर्यत् सुगीनलः परिप्लव सुतस्तस्मान् मेधावी सुनयात्मजः प्रपञ्चयस्ततो दुर्वस्तिमिस्तस्मात् जनिष्यति दुर्वस्तिमिस्तस्मात् जनिष्यति निविर्बृहत्तस्तस्मात् सदानीक सुतासजः सदानिकत् दुर्दमनस्तस्यापत्यं महीनरः दण्डपाणिर्निमेस्तस्य क्षेमगो बविदान्तपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षिसत्कृतः क्षेमकं प्राप्य राजानं संस्थानं प्राप्स्यति वै खलु अधमाहतराजानः बविदारो वदामि ते प्रविदा सहते वस्य मा जारिर्यच्युतशवः अदो ऐदायस्तस्यापि निरमित्राद तत्सदः सुनक्षत्रात् बृहत्सेन अब्ध कर्मजित् ततः सुदञ्जयात् विप्रः शुचिस्तस्य भविष्यति क्षेमादः सुवृतस्तस्मात् धर्मसूत्रः समस्ततः तिमत्सेनाद सुमतिः सुबलः जनिता ततः सुनीतः सत्यजित् तद यशजित् यत् रुकुञ्चयः बाहुततश्च वो बालः भाव्य साहस्रवत्सरं श्री हरे नमः शर्मः गोविगार्जुनस्मरणं गोविन्द गोविन्द अदत्रैवं सत्यः शिशुवाच अणोः सभानरश्चक्षु परोक्षश्च त्रयस्सुतः सभानरात् कालनरः सञ्जयस्तत्सुतस्ततः जनमेजयस्तस्य पुत्रः महाशीलः महामणः उसीनरस्तिदिक्षश्च महामनस आत्मजो
आत्मजो शिविर्वणः समीर दक्ष चत्वारो सत्वारो उशीनर आत्मजाः चत्वार उशीनर आत्मजाः वृषादर्प सुवीरश्चः पत्र कैकेय आत्मजः शिवेश्चत्वार यावांस्तिदिक्षोश्च वृषत्रतः अदो होम अदसुतवः बलिः सुतवसो अभवत् अंगभंग कलिंगात्यः सूक्ष्म पुण्ड्रांत्र संचिताः चक्रतीर्कतमसो बले क्षेत्रे महिक्षितः चक्रोस्पनाम्ना ऋषियान् षडिमान् प्राच्यकांश्चते खणबाणः अंगदः जक्ष्णे तस्मात् दिविरादस्ततः सुधा धर्मरथो यस्य जक्ष्णे चित्रधः प्रजः रामपादैदिक्यादस्तस्मै दशरथ खसका शान्तां स्वकन्याम प्रायचित् ऋष्यशृङ्ग उदाह उवाहतां देवप्रसदियं रामः अणिनिर्हरिणी सुतम नाट्यसङ्गीतवादित्रैर्विप्रामालिङ्गनार्हणिः सदराक्षः अणपत्यस्यः निरूप्यष्टिं मरुत्वतः प्रजामदात् दशरथः ज्ञानः लेभे अप्रजाप्रजः शतरङ्गः रामपदात् पृथुराक्षस्तु तत्सुतः बृहत् कर्मा बृहत्पाणश्च तत्सुतः आद्यात् बृहन्माणस्तस्मात् जयत्रथ उदाहृतः वजयस्तस्य सम्भूत्यां ततः तृतिराजायत तदव्रतस्तस्य सत्कर्मादिरतस्ततः यो असो गङ्गातले क्रीडन् मञ्जूषान्तर्गतं शिशुं कृत्यापवित्तं काणिनम् अणपत्याहरत् सुदं वृषसेन सुतस्तस्य कर्णस्य जगदीपदेः ऋष्यश्च धनयो बभ्रुः सेदुस्तस्य आर्तस्तस्य गान्धरस्तस्य धर्मस्ततो नृतः तदस्य दुर्मणस्तस्मात् प्रचेदः प्राचेदसमसतम म्लचा अधिपतयो अभुवन् उदीच्यं दिशमाश्रिताः दुर्वासश्च सुतः भक्ष्णिर्भक्ष्णिर्भर्गो अथ बाणुमान् त्रिबाणुस्तत्सुतो अस्यापि करन्तम उदारधिः मर्दस्तत्सुतो अपुत्रः पुत्रं पौरवम् अन्वभूत् दुष्यन्तः स पुनर्भेजः स्वं वंशं राज्यकामगः यद ज्येष्ठपुत्रस्य यदुर्वंशं नरषभः वर्णयामि महापुण्यं सर्वपापहरं नृणां यदुर्वंशं नरश्रुत्वा सर्वपापैः प्रमुच्यते यत्रावतीर्ण भगवान् परमात्मा नराकृतिः यदो सहरजित् क्रोष्टा नलो त्रिभुरिति सुताः चत्वार सोर्णवस्तत्र सदजित् प्रथमात्मजः महाहयो वेण हयो हयश्चेदि तत्सुताः धर्मस्तुः हयसुतो नेत्र कुन्ते पिता ततः सोहञ्जिर् अभवत् कुन्तिर्महिष्मान् भद्रसेनकः सोहञ्जिरभवत् कुन्तिर्महिष्मान् भद्रसेनकः दुर्मदः भद्रसेनस्य तनकः कृतवीर्यसूः कृतग्निकृतवर्मा च कृतौजाः नरकात्मजाः अर्जुनः कृतवीर्यस्य सप्ततीवेश्वरो अभवत् तात्तात्रेय हरेरंसात् प्राप्तयोग महागुणः ननुनम कार्तवीर्यस्य कदिमं प्रयास्यन्ति पार्थिवः यज्ञदान तपो योग श्रुतवीर्य जयादिभिः पञ्चाशीति सहस्राणि ह्यव्याहत बलसमः अनष्टवित्तस्मरणो उभज अक्षय्य षट्पशु तस्य पुत्र सहस्रेषु पंजैवोर्वरिता मृदे जयत्पद सूरसेनः वृषभः मदरोज्जितः जयत्पदात् तालजङ्गस्तस्य पुत्रशतं त्वभूत् शतं यत् तालजङ्गाख्यं और्वदेजोपसंस्कृतं तेषां ज्येष्ठवीर्यपुत्रः वृष्णिः पुत्र मदो स्मृतः तस्य पुत्रशतं त्वासीत् वृष्णिज्येष्ठं यदकुलं माधव वृष्णयो राजनि यादवाश्चेदि संचितः यदुपुत्रस्य च क्रोष्टो पुत्रो विधिनवांस्ततः स्वाहिस्ततो ऋषे गुर्वैः तस्य चित्रतस्ततः ससवेन्द्रमहायोगी महाभोजो महानभूत् चतुर्दश महारत्न चक्रवर्त्य पराजितः तस्य पत्नी सहस्राणां दशाणां सुमहायशः दशलक्ष सहस्राणि पुत्राणां दास्पति जनत् तेषां तु षट्प्रधानानां पृथुसवस आत्मजः सधर्मो नामोसना तस्यः अयमेध शतस्य याज्ञे
तत्सुतरुचकस्तस्य पञ्चासन्न आत्मजा शृणु वर्जित रुक्मेषु ऋदुजामघ संहिताः जामगस्तप्रजो अप्यन्यां बाध्यं शैप्यापदीर्भयात् नाविन्दशत्रुभवनात् भोज्यं कन्याम् आहारषित् अधस्तं तं निरीक्ष्याः शैप्यापदिमवर्षिता केयं कुहुकवत्सामस्तानम् रथमारोपिते वै सुषादवेत् अभिहिते स्मयन्ति पतिब्रवीत् अहं वन्द्या सपत्नी च सुषा मे युज्यते कथम् त्यनयस्यसि यं जाते तस्येयम् उपयुज्यते अन्नमोदन्त तत्स्वे देवा पितरः च शैप्यगर्भम् अदात् काले कौमारं सुषुवे शुभम् स विदर्प इति प्रोक्तः उभयेमे स्नुषां सदिमे श्रीहरे नमः शर्म गोपिकार्जुन गोविंदा गोविंदा இதோட இன்னும் ஒரு அத்தியாயம், இந்த அத்தியாயத்தோட இந்த 24வது அத்தியாயத்தோட 9வது ஸ்கந்தம் பூர்த்தி அடையுது. அப்போ 3 அத்தியாயம் கிருஷ்ணாவதாரம் படிக்கணும், 10வது ஸ்கந்தத்தில் பாடணும். அது சதுர்விंशत्यः श्रीशुकवाच तस्यां विदर्पाचनयत् पुत्र नाम्नः कुशकृतौ तदीयं रामपादं च विदर्पकुलनन्तनं रामपादासुदौ बप्रो पितराजायत कौशिकस्तत्सुतस्तस्मात् चेदिश्चैत्यात् यो नृप. அதாவது நம்ம மற்ற வேலைகளையும் பார்க்கணும், அதனால நம்ம லேட்டாக படிக்கிறோம். விட்டு படிக்கிறதால கொஞ்சம் லேட்டாக தான் படிக்கிறோம், தொடர்ந்து படிக்க முடியாது. மற்ற வேலைகளையும் பார்க்கலாம் வீட்டில், அதனால் கொஞ்சம் லேட்டாக பண்ணி பண்ணால் நான் கொஞ்சம் பொழுது போச்சு. இப்போ இருட்டாகி போச்சு, அதனால் கண்ணு சதுரடியுது. இப்போ இருட்டில் படிக்கிறேன். இப்போ இருட்டில் கொஞ்சம் வெளிச்சத்தை டியூப்லைட் வெளிச்சத்தில் படிக்கிறேன், அதனால் ரொம்ப வெளிச்சம் இல்லை. பொருளுக்கு நல்லா பொழுது போச்சு, கொஞ்சம் சாயங்காலம் டைம் ஆகி போச்சு. அதான் இருட்டுற நேரம் வந்துச்சு இப்போது, அதனால் படிக்கிறது கொஞ்சம் கஷ்டமாக இருக்குது, வேறு ஒன்றும் இல்லை. நல்லா பொழுது நல்லா இப்போ பகலில் படித்தா நல்லா தெளிவாக படிக்கலாம். அதனால் ஏதோ பகவான் பார்த்துட்டு அவள் தான். அதை சதுர்விंशत्यः. ஏன்னா நம்ம லேட்டாக முடிக்கிறதுக்கு காரணம் என்னன்னா மற்ற வேலைகளையும் பார்க்கணும், பாவதமும் பாராயணம் பண்ணணும் இல்லையா. அதை சதுர்விंशत्यः श्रीशुकवाच तस्यां विदर्प अचनयत् पुत्र नाम्नः कुशकृतौ तदीयं रामपादं च विदर्पकुलनन्तनं रामपादासुदो बप्रो पितराजायत कौशिकस्तत्सुतस्तस्मात् चेदिश्चैत्यात् यो नृप. कदस्य कुन्तिः पुत्र अभूत् दृष्टिस्तस्यात् निर्वृतिः ततो दशार्को नाम्नाभूत् तस्य व्योमः सुतस्ततः जीमूतः विकृतिस्तस्य यस्य भीमरथः सुतः ततो नवरथपुत्रः जातः दशरथस्ततः करिम्भिः सुगुणे पुत्रः देवरातस्तदा आत्मजः देवशस्त्रस्ततस्तस्य सुवधुः गुरुवशादनोः उरुहत्रस्तनो वत्रस्तस्यायुः सात्वतस्ततः भजमानः भजिद्दिव्यो वृष्णिदेवावृतो अन्तकः सात्वतस्य सुतात् सप्तः महाभोजश्च पारिषः भजमानस्य लिम्लोचि पिङ्गिनो दृष्टिरेव च एकस्याम् आत्मजः पत्न्याम् अन्यस्यां च त्रयसुधाः साधजश्च सहर्षिजित् ऐदाजित् इति प्रभो देवावृतः सुतस्तयो श्लोकौ पठन्त्यमु यदैव शृणुमः दूरात् संवस्यामस्तदान्तिकात्. वपुश्रेष्ठ मनुष्याणां देवदेवावृतः समः पुरुषः 65 षट्सहस्राणि चाष्ट च ये अमृतत्वम् अनुप्राप्तः वप्रो देवावृतादपि महाभोज अभि धर्मात्मा बोधः आसंस्तदन्वये. कृष्ण समित्रपुत्र अभूत् युधाजिश्च परन्तपः शनिस्तस्याम् अमित्रश्च निम्नः अभूत् अणुमित्रतः सत्रार्जितः प्रसेनश्च निम्नस्याप्यासदौ अणुमित्रसदौ यो अन्यः शनिस्तस्यात् सत्यः युधनः सात्यगिर्वै जयस्तस्य कुलिस्ततः युगन्तरो अणुमित्रस्य वृष्टिः पुत्रो अपरस्ततः स्वबल्कश्चित्रतश्च गान्तिन्यां च स्वबल्कतः अक्रूर प्रमुखा आसन् पुत्रः द्वादश विश्वतः आसङ्ग सारमेयाश्च मृदुवित् गिरिः धर्मवृत्त सुकर्मा च क्षेत्रोपेक्षो हरिमत्तनः शत्रुघ्नः कन्दमातश्च प्रतिबाहुश्च द्वादश तेषां स्वसा शुचिराख्या त्वा अक्रूरे सुतावपि देववान् उपदेवश्च ततः चित्रदात्मजः पुदुर्विदुरदात्याश्च बहवो वृष्णिनान्तनाः गुकुरो
वजमानस्य शुचिः कंबलबर्हिषः उग्रस्य सुतः भक्ष्णिर्विलोम तनयस्ततः कबोदरोमा तस्यानः सखा यस्य च तुम्बुरुः आन्तको तुन्दिभ्यस्तस्मात् हरित्यदः सुपुनर्वसुः दस्याहुकी च कन्या शैवाहुकात्मजो देवकश्च वक्रसेनस्थः चत्वारः देवकात्मजः देववान् उपदेवश्चः सुदेवः सुदेववर्तनः तेषां स्वसारं सप्तासन् तृतदेवादयो नृभः शान्तिदेवा देव उपदेव च श्रीदेव देवरक्षिता सह देवो देवकीच्छः वसुदेव उवाहबाधाः कंससुनाम न्यक्रोधः कंगसङ्कु सुहुस्तदा राष्ट्रबालादः सृष्टिश्च दृष्टिमानोक्रसेनयः कंसवदी गंगः सुरभु राष्ट्रपालिका वक्रसेन दुहितरहो वसुदेव अनुजस्त्रियः सूरो विदुरदासीत् भजमानः सुधस्ततः सुनिस्तस्मात् स्वयं भोजो हृदिगस्तत्सुतो मतः देवबाहो सदतनुः कृतवर्मणि कृतवर्मेदि तत्सुतः देवमणस्य सूरस्य मारिषः नाम पत्न्यभूत् तस्यां च जनयामास दशपुत्रान् अहल्मषान् वसुदेवं देवबाहम देवश्रवसमानगम संजयं श्यामकं कंगम समीकम पत्सकं मृगम देवतुन्दुभयो नेतुराणका यस्य जन्मनिः वसुदेवं हरेस्थानं वदन्त्यानकतुन्दुभिमे पृथच्च श्रुतिदेवाच्च श्रुतिकीर्तिः सुदर्शवः राजादिदेवी चैदेशं भगिन्यः पञ्चकन्यकाः कुन्दे सख्य पिता सूर्यपुत्रस्य प्रथमदात् सा आवदुर्वाससो विद्यां देवहूतिं प्रदोषितात् तस्य वीर्यपरीक्षार्थम् आजुहाव रविं शुचिं तदेव उपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्ता मे याहि देव क्षमस्व मे अमोघं दर्शनं देवी आदित्ये त्वयि चात्मजम् योनिर्यदा न दुष्येद कर्ताहं ते सुमत्य मे इति तस्यां स आदाय गर्भं सूर्यो दिवं गतः सत्यकुमार संचक्तः तृतीय इव भास्करः तं सत्यजन्नदी दोये कृच्छालोकस्य विप्यदि प्रपितामहस्तामुवाह पाण्डुरुहे सत्यविक्रमः श्रुतदेवं तु कारुषो वृत्तशर्मा समग्रहीत् यस्यामभूत् तन्दवक्त्र ऋषि शब्दो तदेव सुतः कैकेयो दृष्टकेतश्च श्रुतिकीर्तिम् अभिन्तत संदत्तनादयस्तस्य पञ्चासन्न कैकेय्या सुतः राजादिदेव्याम् आवद्यो जयसेनो आजनिष्ठतः तमघोषश्चेति राजः श्रुतशवसमग्रहीत् शिशुपालः सुतस्तस्य गदितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतु बृहत्बलौ हंसवत्यां देवश्रवसः सुवीरः यशुमांस्तथा गङ्गायाम् आणगज्जातः सत्यजित् पुरजित् तथा सञ्जयो राष्ट्रपाल्यां च वृषदुर्मर्शनादिकान् हरिकेश हिरण्याक्षो सूरभूम्यां च श्यामकः वृषकेश्याम् अप्सरसि मृगादीन् वत्सकस्तथा दक्षपुष्करसालादीन् दुर्वाक्ष्यां मृग आददे सुमित्रार्जुनपालादीन् चमिकात् सुदामिनी शङ्कश्च कर्णिकायां बहि युदधाम् अजयावपि पौरवीरोहिणी पत्रः मदिरः रोचना इला देवकी प्रमुख आसन्नपत्न्या आणगतुन्दुभेः फलं गतं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां कृदादीन् उदपादयत् स्वपत्रपत्रवाहश्च दुर्मदः पत्र एव च पौरव्यास्तनया शेदे बोधात्यः त्वादशापवन् मन्दोपणन्त कृतकसोरात्या मदिरात्मजः कौसल्यः केशिनं त्वयगम् असुत फलनन्तरं रोचनायामदो जातः हस्तहेमाङ्गदातयः इलायां उरुवल्कादीन् यदुमुख्यान् अचिचनत् विपृष्टो त्रिदेवायां वेगे आणगतुन्दुभेः शान्तिदेवात्मजा राजन् समप्रति सुदादयः राजन् समप्रति सुदादयः
राजन कल्पवर्षात्यः उपदेवासुधा दश उपदेवासुधा दश वसहंस शुभम सात्यः श्रीदेवायास्तु षट्सुताः देवरक्षितया तप्तः नवजातः गदादयः वसुदेवः सुदान् अष्टावाददे सहदेवया पूर्वविश्वत मुख्यांस्तः साक्षात् धर्मः वसुनिवः वसुदेवस्तु देवक्यमष्टः पुत्रान् अजिजनत् कीर्तिमन्तं सुषेणं च भद्रसेनम् उदारदीः ऋजुं सम्वर्तनं भद्रं सङ्घर्षणम् अहीश्वरम् अष्टमस्तु तयोरासत्य स्वयमेव हरि किल सुभद्र च महाभागा नवराजन पितामही यदा यदेह धर्मस्य क्षयो व्यत्यश्च पाप्मनः अदा तु भगवान् ईश आत्मानं सृजते हरिः न ह्यस्य जन्मनो हेतुः कर्मणा वा महीपदे आत्मा माया विनयस्य परस्य दृष्टरात्मनः यन्मायाश्चेष्टितं पुंसः सिद्धोत्पत्त्यप्ययाय हि अनुग्रहस्तन्निवृत्ते आत्मलाभाय चेष्यते अक्षयिनीनां पदिविर असुरेर दुर्बलाञ्छनैः बभ आक्रम्यमाणाय अभाराय कृतोद्यमः कर्मन् अवरिमेयानि मनसापि सुरेश्वरः सह संघर्षणाश्चक्रे भगवान् मधुसूदनः खलो जनिष्यमाणानां दुःखशोक तमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यदनत् यशः यस्मिन् सत्कर्णपीयूषे यशस्तीर्थवरे सकृत् स्वत्राञ्जलि उपस्पृश्य तुनिते कर्म वासनां भोजविष्णु मधु सूरसेन दशार्कगैः श्लाघनीये हितः सस्वत् गुरुसञ्जय पाण्डुभिः स्निग्धस्मिते वाक्य विक्रमलीलया तुलोकं रमयामास मूर्त्या सर्वांगरम्यया यशरणं मकरकुण्डल चारुकर्ण राजत् खगोल सुभगम स विलासहासं नित्योत्सवं तत्रुपुर्तृषिभिः पिबन्त्यो नार्यो नराश्च मुदितः कुपिता इमेश्च जातो गत पुत्रगृहात् रजमेदिदात्तो हत्वा रिबन सुत सदानि कृतोरुदारः उत्पत्तिदेशु पुरुषः कृतिभिः समीजे आत्मानम् आत्मनिगमं प्रदयञ्जनेषु प्रीत्या सवै गुरुपरम सवयन् गुरूणाम् अन्धसमुत्तकलिना यदि भूपचम्बः दृष्ट्या विधूय विजये जयम् उत्पिकोष्य प्रोच्चत्वाय चम्परं समगात् दृष्ट्या विधूय विजये जयम् उत्पिकोष्य प्रोच्चत्वाय च परम समगात् स्वदाम श्रीमद् भागवते महापुराणे वैयासिकम् अष्टादशसहस्रं पारमहंस्यां संहितायां नवम स्कन्धे श्री सूर्य सोम वंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंशो अध्यायः इति नवम स्कन्ध समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः श्री नमः गोपिकार्जुन स्मरण गोविंद गोविंद अप्पा जय जानकांत स्मरण जय जय राम राम ಹಬ್ಬ 9వ ಸ್ಕಂದ ಪೂರ್ತಿಯಾಗಿ 10వ ಸ್ಕಂದ 3 ಅಧ್ಯಾಯ ಪಾರಾಯಣ ಮಾಡು. ರಾಮ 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 ಸೀತಾಪತಿ ರಾಮ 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 श्री हरे नमः शरण गोपिकार्जुन स्मरण गोविंद गोविंद இப்போ வந்து நம்ம 10వ ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணலாம். ராம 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 ஓம் நமோ பகவதே வாசுதேவாய ஸ்ரீமத் பாகவத மகாபுராணம் தசம ஸ்கந்தः पूर्वार्थः अथ प्रथम अध्यायः राजोवाच இந்த சாட்சி வச்சு தான் பாராயணம் பண்ணணும். ஏன்னா கொஞ்சம் இருட்டாகி போச்சு, அதனால दसम स्कंदः पूर्वार्थः अथ प्रथम अध्यायः राजोवाच अदित वंश विस्तार भवता सोमसूर्यो राक्षं वंशाणां चरितं परमात्पदं यदस्य धर्मशीलस्य निद्रां मुनिसत्तम तत्रांशेन अवतीर्णस्य विष्णुवेद्यानि संशनः अवधेर्य यदर्वंशे भगवान् भूतपावनः कृतवान् यानि विस्मात्मः दानेन वदविस्तरात् निवृत्तदर्शि उपगीयमाणात् ववंशतात् श्रोत्र मनोभिरामात्
क उत्तम श्लोक गुणानुवादात् पुमन् विरज्येत विना पशुघ्नात् पितामहा मे समरे अमरं जय देवव्रतात्यादिरतिस्तिमिङ्गलैः दुरत्ययं कौरव संज्ञ साखरं कृत्वा धर्मवत्सपदं स्मयत्प्रवाह द्रोण्यस्त्र विपृष्टमिदं मतङ्कं सन्तान बीजं गुरुपाण्डवानां जुगव कुक्षिं गद आत्तचक्र मादश्च मेय शरणं कदायः वीर्याणि दस्याखिल देहवाचम् अन्तर्बहिः पूरुषकालरूपिः प्रयच्छेद मृत्युमुदामृतं च माया मनुष्यस्य वदस्व विद्वन् रोहिण्यस्तनयो प्रोक्तः राम संकर्षणस्तया देवक्य गर्भसम्बद्धः कुतो देहान्तरं विना अस्मान् मुहन्त भगवान् पितुर्गेहात् व्रजं गतः उपवासं न्यादिभिः सात्तं कृतवान् सात्पदां पदिः व्रजे वसन् किमाहुरोन् मधुबुद्ध्यां च केशवः प्रादरं च अपदित् कंसं प्रादुरत्ताददर्शनं ब्रादरं चावदित कंसं मातुरत्ताददर्शनं देहं मानुषम् आश्रित्य कति वर्षाणि वृष्टिभिः यदुपद्यां सम ब्रादरं चावदित कंसं मातुरत्ताददर्शनं देहं मानुषम् आश्रित्य कति वर्षाणि वृष्टिभिः यदुपद्यां सह वात्सित्य पत्न्यः कत्यभवन् प्रभो एतदन्यश्च सर्वमहे मुने कृष्णवचेष्टतम भक्तुमर्हस्य सर्वज्ञ शतदानाय विस्तुतं नैषाद्यदुत्सहः शृण्वां त्यक्तोदमपि बाधदे पिबन्तं तन्मुखां भोजच्युतं हरिकथामृतं सुदुवाच एवं नशंस भृगुनन्तन साधुवादं वैयासिकित्स भगवानद विष्णुरादं प्रत्यर्च कृष्णचरितं कलिकल्मशक्नं याहत् मारपद भागवत प्रधानः शिशुगोवाच सम्यक् व्यवसिता बुद्धिस्तव राजर्षि सत्तम वासुदेव कथायं ते यज्जात नैष्टिकर्धिः वासुदेव कथा प्रश्नः पुरुषंस्त्रीं पुनादिः भक्तारं प्रत्यगं श्रोत्रं तत्पादशरणं यथा भूमि तृप्त नृपव्याध दैत्यानेक शतायुधि आक्रंत भूरिभरण ब्रह्मांडं शरणं ययो वोबत्वाश्रमुखी किन्नाक्रंतन्ति कर्णं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वम् अचो अवोचत ब्रह्म तदुपदाद्याद सह देवैस्तया सह जघाम सत्रिनयन स्थिरं क्षीरभयोनिधेः तत्र गत्वा जगन्नाथं देवदेवं वृषाकविं जगन्नाथं देवदेवं वृषाकविं पुरुषं पुरुषसूक्तेन उपदस्ते समाहितः गिरं समादो गगने समीरितं दशम्य वेदस्त्रीदशानुवाचः गां पौरुषे मे शृणुतामरा पुनर्विधीयतामास्तु तदैव माचिरं परैव पुंसावतृतो तराज्वरो भवतुरांस यदुषोपजन्यतां स यावदुर्या परमेश्वरेश्वरः स्वकालशक्त्या शपयं चरेत् भुवि वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनेष्यते तत्प्रियात्तं सम्भवन्तु सरस्त्रियः वासुदेव कलान्दः सहस्रवदन स्वराट् अकृत भविता देव हरे प्रिय चिकित्सया कृष्णन्माया भगवती यया सम्मोहितं जगत् आदिष्ट प्रवणं सेना कार्यार्थे सम्भविष्यति शेषगोवाच इत्यादिश्च अमरगणान् प्रजापतिर्पतिर्विभुः आश्वास्यच्च महिं गीर्भिः स्वधाम परमं जयुः सूरसेनो यदिपतिर्मधुरामावसन् पुरीं माधुरान् सूरसेनांश्च वृषियान् बुभुजे सुरः राजधानि ततः सर्वयाद बभूभुजां मधुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हिचित् चौरिर् वसुदेव कृतोत्पहः देवक्या सूर्यासात्तप्रयाणः रथमारुहत् कुलसेन सुदकंसः स्वसुः प्रिय चिकित्सया तस्मिन् हयानं चक्रः लोकपहि रथ सदैर्वृतः सदुशतं पारिवर्गं गजानं हेममालिनाम् अश्वानां युतं सात्वं रथानां च त्रिशतशतं दासिनां सुकुमारिणां ते सदे समणं कृते दुहित्रदेवकप्रादात् ज्ञानः दुहित्रवत्सरः सङ्गतुर्यमृदङ्गाश्च वेदतुन्दवयः प्रयाणप्रक्रमे तावत् वरवत्वः सुमङ्गलं पदिः प्रकृहिणं कंसम् आभाष्याः शरीरवाक् आशास्त्वम् अष्टमो गर्भो हन्तायाम् अहसे अबुध इत्यस्य कलपावः वोजनं कुलपांसनः बहिनीं हन्तुमारब्धः गद्गपाणिः कचे अकर्हित् तं जगुप्सितमाघर्मा कर्मणं प्रशंसं निरपत्रवं वसुदेव महाबाहव उवाच परिसान्त्वयन् वसुदेववाच श्लाघनीयगुणः सूर्यर्भवान् भोजयशस्करः स कथं भगिनीं हन्यत् स्त्रियम् उद्बाहवर्मणि वृत्तिजन्म वदां वीरदेहेन सकचाय देहे अत्यवाप्तो सदान्ते वा वृत्तिर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देहि कर्माणुप अवसकः देहान्तरम् अणुप्राप्तिः प्राक्तनं त्यजते बभुः अजस्तश्चन् पदैकेन यदैवैकेन गच्छति यदा तृणजलुकैव देहि कर्म गतिं गतः
स्वप्न यदा पश्यति देहमेतृषं मनोहृदयेनाभिनिविष्ट चेतनः दृष्टसुताभ्यां मनसा चिन्तयन् प्रपद्यते तत् किमपि क्षपस्मृतिः यदो यदो तापति दैव चोदितं मनो विकारात्मकमापपञ्चसु गुणेषु मायारचितेषु देह्यसु प्रपद्यमान सगदेन जायते चोदिर्यदैवोदक पार्थिवेश्वतः समीर वेगाणुपदं विभाव्यते एवं स्वमाया रचितेष्वसौ पुमाणुगुणेषु रागाणुगतो विमुह्यते तस्मन्न कस्यचित् द्रोहमाचरत् स तथापितः आत्मनशम् अन्विच्छन् द्रोक्तुर्वै परदोपेयम् एषा दवाणुजा बालः कृपणा पुत्रिकोपमा अन्तं नार्हसि कल्याणी मिमां त्वं दीनवत्सल। शिशुवाच एवं स सामग्रीर्वेदे बोध्यमानो अभिदारुणः न निवर्तन्त कौरव्यः पुरुषादान् अनुवृतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानुगतन्तिभिः प्राप्तं कालं प्रतिव्योढमिदं तत्रान्वपत्यत मृत्युर्बुद्धिमदाबोह्य यावद्बुद्धिबलोदयं यच्च शून्य निवर्त्यते नापराध अस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये श्रवणामिमां सुधामे यदि चायरन् मृत्युर्वहन म्रियेत चेत् विपर्यय वाक्यं न स्यात् पदिर्तादुद्धरत्यया उपस्थितो निवर्त्येत निवृत्तः पुनरापदेत् वियोगयोगयोः अतुष्टतो अन्यन्न निमित्तमस्ति एवं हि जन्तोरपि तिर्विभाव्यः शरीरसंयोग वियोगहेतुः एवं वृश्यतं पापं यावत् आत्मनिदर्शनं पूजयामास वै सौरिर्बहुमानपुरत्सरम् प्रसन्नवदनम्बोजो दृशंसं निरवत्रमं मनसा दूयमानः विहसन्नितमब्रवीत् वसुदेवाच न ह्यस्यास्ते वयं सौम्य यत् वाघाः अशरीरिणि न ह्यस्यास्ते वयं सौम्य यत् वाघाः अशरीरिणि पुत्रान् सर्वं समर्पयिष्ये अस्य यदस्ते भयमुत्थितं। शिशुवाच स्वसुर्वदान् निबव्रते कंसस्तद्वाक्यं सारवित् वसुदेव अविदं प्रेतः प्रशस्य प्राविशत् गृहम् आदकालः उपावृत्ते देवकी सर्वदेवतः पुत्रं प्रशिशुवे चाष्टौ कन्यं चैव अनुवत्सरं कीर्तिमन्तं प्रथमजम कंसायानगतन्तिभिः अल्पयामास कृच्छ्रणः स्वान्द्रदात् अधिविह्वलः किन्तुत्सहं नो साधनां विदुषां किम् अपेक्षितं किम् आहार्यं कतर्ज्ञानमदस्त्यजं किं तदात्मनां दृष्ट्वा समत्वं तच्चौरिः सत्ये चैव व्यवस्थितिमे कंसस्तुष्टमणाराजन् बृहसन्निधम् अब्रवीत् प्रति अधः कुमार अयमन्न ह्यस्मादपि न ह्यस्मादस्ति मे वयम् अष्टमात् युवयोर्गर्भान् मृत्युर्मेः विहितः किल तथेति सुतमादाय ययावाणगतन्तिभिः नाप्यणं तत् तत्भाग्यम् असतो अभिजितात्मनः नन्दत्यजे रुचय गोपः याश्चामेषं च योषितः कृष्णयो वसुदेवदेवख्यात्य वधुस्त्रियः सर्वे वै देवताप्रः उभयोरपि भारतः ज्ञातिको बन्धुसुहृतो ये च कंसमनुव्रताः एत कंसाय भगवान् च संसाप्यत्य नारदः भूमिर्भारायमानो नम दैत्यानं च वदोद्यमं ऋषेर्विनिर्गमे हंसो यदुन्नमत्वा सुरानिधि देवक्यगर्भसम्भूतं विष्णुं च स्वपदं प्रदिः देवक्यं वसुदेवं च निगलिगृहे जातमहनं पुत्रं दयोरजन शङ्कया मातरं पितरं प्रातॄन् सर्वं सह सुहृतस्तदा ग्रन्थि शशुत्रुपो लुप्त राजानः प्रायशो भुवि आत्मानमिह सञ्चातमं जानन् प्राक् विष्णुना हतं महासुरं कारणेन यदिभिः स द्यदत्यद उग्रसं च पितरं यदुभोजान्तकाधिपं स्वयं निगृह्य पुबुजः सूरसेनान् महाबलः इति श्रीमद्भागवते महापुराणे पारमहंस्य संहितायाम् अस्मत्स्कन्धे पूर्वार्धे श्रीकृष्णावतारो उपक्रमे प्रथमोऽध्यायः। श्री नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। जय जानकीकान्तस्मरणं जय जय राम राम। ரெண்டாவது அத்தியாயம் மரணமல்ல ராம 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 இருட்டாயிடுச்சு. அதான் அந்த பேட்டரி வச்சு பாராயணம் பண்ணுறதால கொஞ்சம் ஃபாஸ்ட்டாக ஓடுது கடவுள். अदत् द्वितीय अध्यायः। श्रीशुकोवाच प्रलम्ब भगचाणुर तृणावर्त महासनैः मुष्टिकारिष्ट त्रिविध बोधना केशिदेनुगैः अन्यश्चासुरपूबालिर्बाणभौमादिभिर्युधः। योधनां कथनं चक्रे बलिः माकत संशयः देवबिडिता दिव्यविषः कुरु पञ्चालके गयान्
साल्वान् विदर्पान् विदर्शितान् विदेहान् कौशलानपि वेगतमनुवृन्ताणः नादिः पर्युपासते हरेषु सत्सु बालेषु देवक्या औकुलसेनिना साब्दम वैष्णव धामः यमनन्तं प्रचक्षते गर्भबभूव देवक्य हर्षशोक विवर्तनः भगवानपि विश्वात्मा विदित्वं कंसचं भयं यदनं निजनादानं योगमायं समादिशत् काच्य देवी व्रजं पत्रे गोपगोपीरलङ्कृतं रोहिणी वसुदेवस्य भार्य आस्ते नन्दगोकुले अन्यस्त कंस संविक्तः विपरेषु वसन्तिः देवक्य जडले गर्भं शेषाख्यं ताम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशये अधः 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 अधहं हंसभागेन देवक्यपुत्रतं शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि काचिष्यन्ति मनुष्यास्त्वं सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति पत्रकाळीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणीशानि शारदेत्यम्बिकेति च गर्भसङ्घर्षणार्थं वै प्राहुसङ्घर्षणं भुवि रामेति लोकरमणात् बलं बलवत्युत्सयात् सन्दिष्टैवं भगवतः तदेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गां गदा तत् कदा करोत् गर्भे प्रणीते देवक्य रोहिणीं योगनित्रया अहो विश्रंसितो गर्भहिति गौरा विचकृषुः भगवानपि विश्वात्मा भक्तानाम् अभयङ्करः आविवेशांसभागेन मणानुगतन्दिभिः स विप्रतपौरुषं राम व्राजमाणो यथारभिः दुरासद आदितत्तस्य भूतानां सम्बभूवः तदो जगन्मङ्गलमच्युतांसं समाहितं सुरसुतेन देवी अदार सर्वात्मकम् आत्मबोधं काष्ठा यदा आनन्तकरमनस्तः सा देवकी सर्वजगन्निवास बोधा नितरां न रेचे भोजेन्द्रगेहे अग्निशिखे वृत्तः सरस्वती ज्ञानकले यदा सति तां वीक्षकं सह प्रभया अर्जितान्तरां रोचयन्तीं भवनं शुचिस्मिताम् आहेश मे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमित्रषि किमत्य तस्मिन् करणीयमासुत् मे यदत्त तन्द्रो न विहन्ति विक्रमं स्त्रियाः स्वसुर्गुरुमत्या वदो अयम यशस्वियं हन्ति अणुकालमायुः स एष जीवन खलु संवरेदो वर्तेत यो अत्यन्तं दुसंसिदेन देहे मृदे तं मनुजा सवन्ति अन्ता तम अन्तं तनुमानिनो ध्रुवम् इति घोरतमत् भावात् सन्निवृत्त स्वयं प्रभुः अस्ते प्रदीक्षं तज्जन्मः हरेर्वैराणुबन्तगर्त् आसीन संविशस्तिष्ठन पुञ्चाणः पर्यटन्महिं चिन्तयानो ऋषिकेशम् अपश्यत् तन्मयं जगत् ब्रह्म भवस्य तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं कीर्भिर्वृषणमैडयन् सत्यव्रतं गिर्भिः वृषणमैडयन् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निखिलं च सत्ये सत्यसत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनासुवत्रि वडस्त्रिमूल चतुरसः पंचवेद षडात्मा सप्तत्व कष्टविटवो नवाक्षो दशच्छदि त्रिकगो शादिवृक्षः त्वमेघ देवास्य सतस्प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च तन्माया संवृत चेतसस्त्वां पश्यन्ति नानान विपश्चितो ये विपश्चितरूपान् अवबोध आत्मः क्षेमाय लोकस्य चराचरस्य सत्त्वोपन्नानि सुगावहानि सतमवत्राणि बहुकलानां त्वय्यम्बुजाक्षाखिल सत्त्वधाम्निः समाधिना आवेशत चेतसैके त्वत्पादबोधेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाप्तिं स्वयं समुत्तेज्य सुतस्तरं तिमन भवार्णवं भीमम् अदप्रसौहृदाः भवत्पदाम्बोरुखनाभमत्रते निधाय यादा सतनकृहो भवन् यान्य अरविन्दाक्ष विमुक्तमनिनस्तय्यस्तभावात् अविसुत्तपुत्तयः आर्ह्य कृष्येण परं पदं ततः पदन्त्यतो अनात्कृतं युष्मदङ्ग्रयः तदा निधे माधव तापगा क्वचित् भ्रश्यन्ति मार्गात्वयि बद्धसौहृदः तया वै गुप्ता विचरन्ति निर्भयः विनायकानीकप सत्त्वं विशत्वं शयदे भवान् श्रुतोः शरीरं सय उभायनम् अबुः देवक्रियायोगतपसमाधिभिः तवार्हणं येन जनसमीहते सत्त्वनचेत्तादृतं निजं भवेत् निर्विज्ञानमज्ञानविदापमार्जनं गुणप्रकाशेणानुमीयते भवान् प्रकाशते यस्य च येन वा गुणः नामरूपे गुणजन्म कर्मभिः निरूपितव्ये तव तस्य साक्षिणः मनोवशक्त्याम् अणुमेयवत्मनोः देवक्रियायां प्रदीयन्त्यथाभिः
शृण्वन् गणन संस्मरयं च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते प्रियासु यत्तच्चरणारविन्दयोर् आविष्टचेतन भवाय कल्पते यश्च हरे अस्य भवद परो पदो भुवो वार अवनीतस्तव जन्मनेषधो दृष्ट्याङ्किताम तत्पदकैः सुसो वणे दक्षामधुरां त्यां च दवाणुकम्पिताम् अदे अभवस्य स भवस्य कारणं विना विनोदं पद तर्कयामहे भवो निरोधः स्थितिरप्याभिद्यया कदा यदस्तै अपयाश्रयात्मनि मत्स्यास्पकच्छप नृसिंह वराह हंस राजन्य विप्र विबुधेषु कृतावतारः त्वं पासिनस्त्रिकोणं च यथादुनेश वारं भुव हर यदुत्तम वन्तनं ते दृष्ट्याम्बदे कुक्षिकतः परपमान अंशेन साक्षात् भगवान् भवायनः मा बोत्तु भयं भोजपतिर्मुमुक्षोर्भवत यदुनं भविता तवात्मजः शेषकोवाच इत्यभिष्टूय पुरुषं यत्रूपमाणितं यदा ब्रह्मेशाणो पुरादाय देवा प्रदीयुर्दिवम् श्रीमद्भागवते महापुराणे संहितायां दशमस्कन्धे पूर्वार्थे गर्भगत विष्णुर् ब्रह्मादिकृतस्तुतिर्नाम तृतीयोऽध्यायः। श्री हरे नमः शरण शरण नमः गोपिकार्जुनस्मन् गोविंद गोविंद। जय जानकान्तस्मरण जय जय राम राम। மூணாவது ஸ்கந்தம் இப்போ கிருஷ்ணாவதாரத்தோட பூர்த்தி பண்ணிப்போம். மூணாவது ஸ்கந்தம் மூணாவது அத்தியாயத்தோட இப்போ பூர்த்தி ஆகுது. கிருஷ்ணாவதாரத்தோட பார்த்தோம். ராம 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 ராம. अथ तृतीय अध्यायः श्रीशुकोवाच अथ सर्वगुणभेदः कालः परमशोभनः यस्यैव अजनजन्मक्षं शान्तक्षग्रहदारगम दिशा प्रसेदुर्गगणं निर्मलोडगणोदयं महिमङ्गलपूयश्च परग्राम वृजाकरः नत्यप्रसन्नसरला हृदा जलर्हस्यः त्वजालिकुलसंनादस्तपकः गणराजः भववायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नियस्ते त्वजादीनां शान्तस्तत्र समिन्तत मणां शासन प्रसन्नानिः साधूनाम् असुरतृहां जायमाण अजने तस्मिन् नेतुतुन्दवयोधिभिः जहुकन्नरगन्धर्वस्तुष्टवः सिद्धचारणाः विद्याधर्यस्य नन्दुर अप्सरोभिः समं तदा उमचर्मुनियो देवः सुमनांसि मुदान्विताः मन्तं मन्त्रं जलधरः जगज्जुर् अणुसागरं निषिधे तम उद्बोधे जायमाण जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीत् यदा प्राच्यां दिशन्तरिव पुष्कलः। श्री हरे नमः गोपिकार्जुनस्मन् गोविन्द गोविन्द। कृष्ण वासुदेव नारायण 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 नारायण। तमत्पुदं बालकम् अम्बुजेक्षणं चतुर्भुजं सङ्गगदायुधायुधं श्रीवत्सलक्ष्मं कलशोऽपि कौस्तुभं पीताम्बरं सान्त्रभयोधसौभगं महार्कवैदूर्यकिरीटकुण्डलत्विषा परिष्वक्त सहस्रकुण्डलम् उत्तमकाञ्चङ्गदकङ्कणादिभिर्विरोचमाणं वसुदेव ऐक्षत स विस्मयत्पुल्ल विलोचनो हरिं सुतं विलोक्याणगतुन्दिपिस्तदा कृष्णावतार उत्सव संभ्रम स्पृशन् मुदात्वजप्य आयुधमाप्लुतो गवां। हरे नमः कृष्ण वासुदेव नारायण नमो नमः। कृष्णावतार उत्सव संभ्रम स्पृशन् मुदात्वजप्य आयुधमाप्लुतो गवां अदेनमस्तोद वदार्य पुरुषं परं नताङ्गः कृतधिः कृताञ्जलिः सुरोचषा भारतसूदिकाकृतं विरोचयन्तं कदभिः प्रभाववित्। वसुदेव उवाच असि भवान् साक्षात् पुरुष प्रकृते परः केवल अनुभव आनंद स्पर्भः सर्वभूतिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाकृते त्रिगुणात्मकं तदनुत्तमं स्य प्रविष्ट इव भाव्यसे यदेमेह अविकृतः भावस्तथा दे विकृतः सह नानाविधः पृथक् बोध विराजं जनयन्ति सन्निबध्य समुत्पत्य दृश्यन्ते अनुगता इव यो प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्धि अनिमय लक्षणेन ग्राह्यर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न देहे सर्वस्य सर्वात्मना आत्मवस्तुनः य आत्मनः दृश्यगुणेषु सन्निधि व्यपस्यते स व्यतिरेकतो अबुधः विनानुवादं न च तन्मनीषितं सम्यक् यदस्त्यक्तमुपाततत्पुमान् तत्तस्यः जन्मस्थितिः संयमान् विवह वदन्त्यनेकात् अगुणतविक्रियात् त्वयीश्वरे ब्रह्मणि न विकृत्यते अदाश्रयत्वात् उपचर्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायः विवर्ष्य शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभो रिरक्षुषुर् गृहे अवतीर्णासि ममाखिलेश्वर राजेन्द्र संख्यासुर कोटियुधवैर्निर्युह्यमाणा निखलिष्यसे चमुः अयं त्वसप्यस्तव
जन्मनो गृहे श्रुत्वा कृतांस्ते नियवदित सुरेश्वर सद्य अवतारं पुरुषैः समर्पितं श्रुत्वादनैव अभि शरद्युतायुधः शेषगोवाच अतिनमात्मजं वीक्षः महापुरुषलक्षणं दैवज्ञतम् उपादावत् कंसात् भेदा शुचिस्मिता दैवज्ञवाच रूपं यत्तत् प्राहुरव्यक्तमात्यं ब्रह्मज्योतिः निर्गुणं निर्विकारं सत्ता मात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुः अत्यात्मदेवः नष्टे लोहित विपरात् तापसाने महाबोधेष्वादिबोधम् अवगतेषु व्यक्तं कालवेकेन यादेः भवानेः शिष्यते शेषसंख्यः सो अयं कालस्तस्य दे अव्यक्तवन्तो चेष्टते येन विश्वम् निमेषादिर्वत्सरान्तो महीयं स्तम ते शाणम श्यामधाम प्रपत्ये मत्य मृत्युव्यालभेद पलायन्न लोहन सर्वनिर्भयं नात्य गच्छति तत्पादाब्जं प्राप्ति यत्रुच्च यात्य स्वस्थसेदे वृत्तिरस्मात् अभैधि सत्त्वं घोरा तुक्कसेनात्मजान् नस्त्राहि त्रस्तां वृत्त्यवित्रासहासि रूपं छेदं पौरुषं ज्ञानधिष्ण्यं मा प्रत्यक्ष मां सदृशां कृषिष्टाः जन्मेदे मय्यसो भावो मा विद्यान् मधुसूदन समुद्विजय भवेत् हेदोः कंसाद् अहम् अधीरधीः भवसंहर विस्वात्मन्नदो रूपमलौकिकं शङ्खचक्र गदा पद्मश्रिया जुष्टं चतुर्भुजं विश्वं यदेतत् स्वधनो निशान्ते यदावकाशं पुरुषः परो भवान् विबद्धिसो अयं मम गर्भः अभूत् अहो दृढोगस्य विडम्बनं हि तत् श्रीभगवानुवाच तमेव पूर्वसर्गे अभूः कृष्णे स्वयं भवे सदहि तदायं सतया सदवा दामः प्रजापतिराकल्मषः इमां वै ब्राह्मण आदिष्टः प्रजासर्गे यदा ततः सन्नियम्येन्द्रियक्रामं वेदे परमं तपः वर्षवादा तप हिम कर्मकालगुणाननु सह मानुः श्वासरोध विनिर्तोद मनोमलः शीर्ण पर्णानिलाहार उपशान्तेन चेतसा मत्त कामन् अभिप्सन्तौ मदाराधनं मीहतुः एवं वा तप्यदास्तीव्रं तव परमदुष्करं दिव्यवर्षसहस्राणि त्वादशेयुर्मदात्मनोः तदा वां परिदुष्ट अहम् अमुना वपुषाणके तपसा सत्या नित्यं भक्त्या च हृदि भावितः प्रादुरासं वार्धराट्टे युवयोः कामुदित्सया प्रियताम्बरयुत्युक्ते मातृशोभां वरदत्सुतः अजिष्टग्राम्य विषय अणुपत्यो च तंपति न वप्रादे अववर्कं मे मोहितो मम मायया गते मयि इवां लब्ध्वा परं वत्सदृशं सुदम राम्यान् भोहान् अभुञ्चातां इवां प्राप्त मनोरथो अतृष्वान्यतमं लोके शूलौदार्यगुणैः समम् अहं सुतो वामभवं पृष्टिकल्प इति श्रुतः तयोर्वां पुनरेवाहम् आदित्यामास कश्यपात् उपेन्द्र इति विख्यातः वामनत्वाश्च वामनः उपेन्द्र इति विख्यातो वामनत्वाश्च वामनः तृतीय अस्मिन् भवे अहं वै धेनैव वपुषादवां याद भूयस्तयोर्येव सत्यमे व्याहृतं सति एतत्त्वां दर्शितं रूपं प्राक्जन्मस्मरणाय मे नान्यतमद्भवं ज्ञानं मर्त्यलिङ्गेन जायते इवां मां पुत्रभावेन ब्रह्मभावेन चासकृत् चिन्तयन्तो कृतस्नेहो यास्येदे मद्गतिं पराम शेषगोवाच एतत् आसीत् हरिस्तूष्णीं भगवानात्ममाया पितृसंवत्स्यतो सत्य बभूव प्राक्दर्शिषुः पितृसंवत्स्यतोः सद्य बभूव प्राक्दर्शिषुः अदस्य शौरिर् बहवप्रचोदितः सुतं समादाय स सूदिकागृहात् यदा बहिर्गन्तुं वियेष दर्श्य च या योगमाया जनिनन्दतायः तया सतप्रत्यय सर्ववृत्तिषु त्वास्तेषु भौरेष्वपि सायुधेष्वत द्वारस्तु सर्वः पिहिता दुरत्यः बृहत्कवाडायस कीलशृङ्खलैः ता कृष्णभागे वसुदेव आगते स्वयं व्यवर्यन्त यदा तमोरवे ववर्षपर्जन्य उपांसुकर्जितः शेषान् भगात् वारि निवारयन् पणैः महोनिवर्षत्यसकृत् यमानुजा गंभीरदो यौक जवर्मी पेनिला भयानक वर्त सदा कुला नदी मार्गम तदो सिंधुर्वश्य पदेः अंधव्रजं सौरिरुपेत्य तत्रदान वामन गोपन प्रसुप्तान् अंधव्रजं सौरिरुपेत्य तत्रदान गोपन प्रसुप्तान् उपलप्य नित्रया सुतं यशोदा शयने यदाय तत् सुताम् उपादाय पुनर्गृहाणाघात् दैवक्य शयनयज्ञस्य वसुदेव अदतारिकाम प्रतिमुच्य
पदोर्लोहमास्ते पदोर्लोहमास्ते पूर्वपदावृतः यशोदानंद पत्नी च जातम परम अबुद्ध्यते तदलिंगम परिशांता नित्रय अवगत स्मृति यशोदानंद पत्नी च जातम परम अबुद्ध्यते तदलिंगम परिशांता नित्रय अवगत स्मृति इति श्रीमद्भागवते महापुराणे परमहंस संहितायां दशमस्कन्धे पूर्वार्धे कृष्ण जन्मनि तृतीयाध्यायः अथ चतुर्थाध्यायः श्रीशुकोवाच बहिरन्तपुरद्वारः सर्वा पूर्वपदावृतः अधो बाणत्फलिं श्रुत्वा गृहपालः समुत्थिताः श्रीहरे नमः श्री नमः गोपिकार्जुन गोविंद गोविंद जय जानिकांतस्मरण जय जय राम राम कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः वासुदेवा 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 कृष्णा वासुदेवा नारायण कृष्णा वासुदेवा नारायण नमो नमः सौर साधु मल की जय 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 राम राम श्रीमद भागवत भवन की जय राम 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 कृष्णा वासुदेव नारायण राम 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 कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्र नमस्ते पंकजंगरे कृष्णाय वासुदेवाय हरे परमात्मने प्रणतग्रहनाशाय अय्यो गोविंदाय नमो नमः கிருஷ்ணாவதத்தோட இப்போ 4வது நாள் பாராயணம் பூர்த்தி ஆகுது 4வது நாள் பாராயணம் பூர்த்தி ஆகுது சித்தபதி ராம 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 श्रीराम संगीत की जय षष्ठी प्रजाप्य परिबाले अंतर न्यायन मार्गेण महिमैषः ओ ब्राह्मणप्रिय सोमस्य नित्यं लोका समस्ता सुखिनो भवन्तु பெருசா கிருஷ்ணாவதார உற்சவத்தை பெருசா கொண்டாடுற அளவுக்கு இங்க அந்த அளவுக்கு ஒரு அவகாசம் தரல நான் இன்னும் அதுக்கான ஏற்பாடு பண்ணல. ஏன்னா இப்போ போர் சாந்தி அடையினதுக்காக தான் நம்ம பாராயணம் பண்ணுறோம். நம்ம ரிலாக்ஸாக ஒரு உற்சவமாக கொண்டாடணும் பாகவத பாராயணம் பண்ணணும்னா பண்ணலாம். அதுக்கு பகவான் அனுகிரகம் பண்ணணும். அதான் பண்ணால் தான் கண்டிப்பாக நம்ம நல்லா விமர்சையாக பண்ணலாம். நல்லா கிருஷ்ணாவதார உற்சவம் நல்லா பண்ணணும்னு தான் ஆசை. சரி இப்போ போர்க்கால சமாதானத்துக்காக நம்ம பாராயணம் பண்ணுறோம். சரி ஓகே, அதனால் சிம்பிளாக பண்ணிட்டோம். கிருஷ்ணாவதார உற்சவம் சிம்பிளாக இருக்கட்டும், அவ்வளோதான். பகவான் நாங்கள் உற்சவமாக கொண்டாடுவோம். மனசால உற்சவமாக கொண்டாடி வேண்டியது தான், அவ்வளோதான். மனசால கொண்டாடுறது தான் ரொம்ப விசேஷம். கிருஷ்ண அவதார உற்சவ சம்பிரமா ஸ்புசன் நிஜம் ஐதம் ஆப்லுதோ பவான். 10,000 பசுக்களை தானம் பண்ணாராம் மனசால. அதான் முக்கியம். வசதி வரும்போது அப்போ உண்மையிலே 45வது அத்தியாயத்தில் உண்மையிலே தானம் பண்ணுவார். ஃபர்ஸ்ட் ஆப்பர்ச்சுனிட்டி முதல் தானம் பண்ணுவார் வசுதேவர். 10,000 பசுக்களை மனசால் தானம் பண்ணார் சிறையில் இருக்கும்போது கிருஷ்ணாவதார காலத்தில். அப்போ உண்மையிலே தானம் பண்ணுவார். அது மாதிரி இப்போ நம்ம இப்போ எழுதி வசதி இல்லைன்னா மனசால ஃபஸ்ட்டு நம்ம பகவானை கொண்டாட உற்சவத்தை கொண்டாட வேண்டியது தான். அதான் முக்கியம். மனசால கொண்டாடுறது தான் ரொம்ப விசேஷம். சரி, இப்போ பூர்த்தி பண்ணிப்போம். ராம் ராமம் षष्ठी प्रजाप्य परिपालय अंतर न्यायानि मार्गेण महिमैषः को ब्राह्मणप्रिय सोमस्य नित्यं लोका समस्ता सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी शस्यशालिनी स्वयं स्वपुरहितो ब्राह्मणः सन्तु निर्भयः अपुत्रः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अतनः सतनः सन्तु जीवन्तु शरदं शतं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावत् करोमि यत् सकलं परस्मै नारायण यदि समर्पयामि। रामार्पणमस्तु समस्तु कृष्णार्पणमस्तु। कृष्णा वासुदेव नारायण राम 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 पूर्ति बनेगा। राम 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 श्री राम संगीत की जय, श्रीमद भागवत भवन की जय, सौर साधु मल की जय, आंजनेय स्वामी की जय, सौर साधु मल की जय। राम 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 राम।